मंडपे श्री गंगावारवती प्रभराम्बाजमे मल्लिकार्जुनस्वामी देवता सन्निधौ अस्मिन् वर्तमान व्यवहारकृतान्तरमानेन प्रभवाति 8 संवत्सराणां मध्ये श्री क्रोधनाम संवत्सरे उत्तरायणे शरदृतौ माघमासे शुक्लपक्षे पौर्णम्यां शुभवासरे सौम्यवासरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुणविशेषण विशिष्टायां शुभतिथौ यजमानस्य सर्वेषां भक्तजनानां आयुरारोग्यैश्वर्याभिवृद्धिर्धर्मकाम्यमोक्षचतुर्विधफलप्रदार्थसिद्ध्यर्थं दशपूर्वेषां दशापरेषां मध्वंशानां मातृवंशानां सर्वेषां पितॄणां नरकादित्येर्यशाश्वतसदाशिवलोके निवाससिद्ध्यर्थं चिरैः सूर्यमण्डलपर्यन्तं पुराशेर्वरदासावधाने एकैकतावकचक्रमेण सदाशिवलोके निवाससिद्ध्यर्थं यमैश्वर्यमण्डलपर्यन्तं कृतराशेर्वरदासावधाने एकैकयवापकचक्रमेण सर्वदाशिवकरस्मन्तकाले सदाशिवलोके निवाससिद्ध्यर्थं माहेर्ध्रुवमण्डलपर्यन्तं कृतराशेर्वरदासावधाने एकैकमाशापकचक्रमेण सर्वदाशिवकरस्मन्तकाले सदाशिवलोके निवाससिद्ध्यर्थं शतकमयुजमानेन एकैकमापकचक्रमेण सर्वदाशिवकरस्मन्तकाले सदाशिवलोके निवाससिद्ध्यर्थं शिवस्यारोग्यामीप्यसारोग्यायप्राप्त्यर्थं कारणागमोक्तप्रकारेण कन्यादानमहं करिष्ये कन्यां मृगसम्पन्नां कनकाभरणैर्गिरां दास्यामि शम्भवेतव्यं शिवलोके जिगीषया कन्येमाभूया कन्ये मे देवात्सुयो कन्ये मे सर्वतो भूयास्तुतानां मोक्षमाणयान् विश्वम्भराः सर्वभूताः साक्षिण्य सर्वदेवताः अमराम्बां दास्यामि धारणाय वै ीं श्रीराय श्रीमते प्रेतोऽहं प्रेच्छामि धर्मकामार्थसिद्धये सर्वकामार्थसिद्धये चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु परानन्दचिदाकाशलवासुदेव गोत्रोद्भवस्य त्रिकूटपर्वतराजवर्मणो नप्त्री चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु परानन्दचिदाकाशपरवासुदेव गोत्रोद्भवस्य गन्धमादनपर्वतराजवर्मणः पौत्री चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु परानन्दचिदाकाशपरवासुदेव गोत्रोद्भवस्य हिमवत्पर्वतराजवर्मणः पुत्री चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु परानन्दचिदाकाशपरवासुदेव गोत्रोद्भवी ब्रह्मपुराणीश्वरीं ब्रह्मरामायणाम्नीं कन्यां चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु निरावरणपरानन्दपरशिवगोत्रोद्भवस्य शिवशर्मणो नप्त्रे चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु निरावरणपरानन्दपरशिवगोत्रोद्भवस्य शिवशर्मणः पौत्राय चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु निरावरणपरानन्दपरशिवगोत्रोद्भवस्य महेश्वरशर्मणः पुत्राय पर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु